हरि महिमा सचिन गाए, चरणों में शीश झुकाए। हरि महिमा सचिन गाए, चरणों में शीश झुकाए। झुक गए सारा भक्त परिवार, तेरी मोर पीछ के आगे। झुक गए बड़े बड़े सरदार, तेरी मोर पीछ के आगे। गुरु गुणधर नंदी हमारे, हमें प्राणों से भी प्यारे। गुरु गुणधर नंदी हमारे, हमें प्राणों से भी प्यारे। झुक गए बड़े बड़े साहूकार, तेरी मोर पीछ के आगे। झुक गए बड़े बड़े साहूकार, तेरी मोर पीछ के आगे। झुक गए बड़े बड़े सरदार, तेरी मोर पीछ के आगे। आचार्य श्री गुणधर नंदी चरणेभ्यो अनर्घ्य पद प्राप्तये अर्घ्यं निर्वपामीति स्वाहा। अध्यान मध्ये जम्बूद्वीपे भरतक्षेत्रे आयखण्डे भारतदेशे कर्णाटक नवग्रह तीर्थक्षेत्रे सकल रोग शोक निवारणार्थम इदं महाशांति धारा करोमि स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं रं मं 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 जं जं जिं जिं चिमूर्ते भगवते श्रीमते ओमां कुरुं ऋषि गुणधर नाम देश पापं खंड खंड हनाना the the पच पच पाचे पाचे कुट कुट शीघ्र शीघ्र राम जं जीवन स वाचां चीं चुं चुं राम ह्रीं द्रामूर्ति भगवते श्रीमते ठ श्री गुणधनी नाम देश श्रीरस्तु सिद्धिरस्तु पुष्टिरस्तु शांति कांति कल्याणमस्तु स्वाहा। ओम निखिल भुवन मंगले भूत जन संप्राप्त वर अभिनव काला गुरु कुंकुमार चंदन सुगंध सौरभाज तला विगलित मद मुदित मधुकर निराकरार्थ परमेश्वर पवित्र स्पर्शन गंध गंध गुणधनी नाम देश शांतिं करोतु कांतिमायुष करोतु कल्याणं प्रादुकरोतु सौभाग्यं सन्तनोतु आरोग्यमातनोतु संपदं संपादयतु विपदावसायतु यशो विकासयतु मनः प्रसादयतु आयुर्यं श्रियं श्लाघयतु सिद्धिं सिद्धयतु बुद्धिं वर्धयतु श्रेयं श्नातु प्रत्ययं श्नातु अभिनन्दिमारयतु मनोरथं परपरम राम जं जिं च श्रियं स्वाहा। ओम नमो रते भगवते श्रीमते तिलकनाथाय घातिकनाथाय अष्टमहाप्रदान दर्शनताय अनंत दर्शन वीर सुखात्मकाय अष्टादोष रहिताय पंचमलसमताय नवदशताय दश विशेष संहिता देवाय धर्मांच कर धर्मोचर विरुचम गंधोदक परिपूर्णनिक विचित्र मणिमय कलशादद रम जम जिम क्लीं द्रवदय स्वाम। ओम ह्रीं शीतोत्पन्नान शीतलो भगवान सीतापान्तु शिमनस्त्वाम गंधोदपदानाभिनंदनो भगवान गंधापान्तु शिमस्त्वाम अक्षतोपदानानंतो भगवान अक्षयपान्तु शिमस्त्वाम पुष्पदंत परिणाम पुष्पाणि पान्तु शिमनस्त्वाम नैवेद्य प्रदाने मिनातो भगवान पीयूष पिंडा पान्तु शिमस्त्वाम दीप प्रदान चंद कर्पूर माणिक दीपा पान्तु शिमस्त्वाम धूप प्रदान धर्मनाथो भगवान गुगलादि दशांगा धूपा पान्तु श्रीमंगलस्त्वाम फल प्रदान पार्श्वनाथ क्रमानर्घ्य परंतु शिमस्त्वाम अर्हंत पान्त्वा सद्धर्म सिद्धा पान्त आचार्य पान्त्वा सिद्ध उपाधे पान्त सुण साधु पान्त अन्नदान विज्ञानमस्त्वा। ओम ह्रीं 24 तीर्थंकर जलादि अर्घ्यम निरूपामिति स्वाम। आइए 24 तीर्थंकरों 24 पुष्प अर्पण करते हैं। ओम ह्रीं वृषभ स्वामिना श्रीपाद प्रदाष्टक्रमिणास्त्वाम अजित स्वामिना जय शक्तिर्भवत्वाम संभव स्वामिना श्रीपाद गुण गुणाचास्त्वाम अभिनंदन स्वामिना श्रीपामृतं पृच्छन्त्वा पद्सुमति स्वामिना श्रीपाद्वामृतं पवित्रं पृच्छन्त्वा पद्मापर स्वामिना दयं पृच्छन्त्वा श्रीपार्श्व स्वामिना श्रीपाक्रम चास्त्वा चंद्रप्रभ स्वामिना श्रीपादय चंद्र तेजस्त्वा पुष्पदंत स्वामिना श्रीपाद शुभकरत्वा श्रीतर स्वामिना श्रीपाद शुभकर्म श्रेयं श्रीकरत्वा वासुरतत्रे वासुकरोत्वा विमल स्वामिना श्रीपाद सद्धर्मा वृद्धि चास्त्वा अनंतनाथ स्वामिना श्रीपादाक्ष अनेक धनदान वृद्धि रक्षणमस्त्वा धर्मनाथ स्वामिना श्रीपाद प्रसर पृथ्वारद परमेश्वर सर्वज्ञ परमेटे शांतिनाथ शांति करोत्वा अर्हज्य पुंतुनाथ स्वामिना श्रीपाद प्रसाद विवृद्धि करोत्वा अर्हजन स्वामिना श्रीपाद परंपरंकलेनत्वा मलिनाथ अर्चन करोत्वा मुनिनाथ स्वामिना श्रीपाद प्रसाद सम्यक दर्शन चास्त्वा नमीनाथ स्वामिना श्रीपाद प्रसम्य ज्ञान चास्त्वा ऋष्णि स्वामिना क्षेम च ददात्वा श्रीमद पार्श्वभट्ट सर्वविघ्नस्तु वर्धमान स्वामिना श्रीपाद प्रसम्य दर्शन चास्त्वा श्रीमदारद सर्वज्ञ परम शांति भट्ट परम दर्शदत्ता वृषभादि महातिमार वर्धमान तीर्थंकर सर्वज्ञ तत्वनित्यतायं त्रिलोक्य दीर्घ जाति तनुत देवानेक गुण गण शत सहस्रांकर द्विदेवरा पंच महाकल्याण अष्ट महाप्राचीर चतुर्दश दस अतिशय विशेष संप्राप्त इंद्र चक्र बलदेवाल भूत दिव्य प्रभग सिद्ध। द्वा परमकल्याण प्रसिद्धि पृच्छन्तु ओम पश्यति सहस्रलंकर्त सार्वभौमराजाधिराज परमेश्वर मंदकंजा प्रेन्तां प्रेन्तां मते ज्ञानश्वा प्रेन्तां प्रेन्तां कोष्ठपति बीजपद श्वा प्रेन्तां प्रेन्तां जलचान जंगाचान तंतुचन भूमिचन आकाशन श्वा प्रेन्तां प्रेन्तां मनोबली वच्चवले कायवले श्वा प्रेन्तां प्रेन्तां उग्रतपो महातपश्वा प्रेन्तां प्रेन्तां मतिस्वतवधि मन प्रे केवल ज्ञानेश्वा प्रेन्तां प्रेन्तां यमावरुण कुबेर वाशेश्वा प्रेन्तां प्रेन्तां अनंत वासुकी तक्षक कर्कोट पद्म महापद्म शंकुल विजय मोरगश्वा प्रेन्तां प्रेन्तां इंद्राग्नि निरेत वरुण कुबेरेशांदर दळेंद्र सोम दस्तिक शिवा प्रेन्तां प्रेन्तां सुरा सुरेंद्र चमर चार मराचरण सिद्ध विद्याधर किन्नर किम रक्ष पुत्र सुपुत्र सुस्वा प्रेन्तां प्रेन्तां बुध शुक्र बृहस्पति केतु शनि अंगारक राहु तारकादि महाज्योति देवता प्रेन्तां प्रेन्तां विंशति भुवन देवता श्वा प्रेन्तां षोडशवंत देवता श्वा प्रेन्तां प्रेन्तां जनका श्वा प्रेन्तां प्रेन्तां जनमातृका देवता श्वा प्रेन्तां चतुर्यक्षश्वा प्रेन्ति शासन देवता श्वा प्रेन्तां कमलवासी देवता श्वा प्रेन्तां प्रेन्तां पंचतिथि देवता श्वा प्रेन्तां प्रेन्ता नवग्रहमेन्द्र देवता श्वा प्रेन्ता श्वा प्रेन्तां ಆ ಸಕಲ ಸಿದ್ಧ ಸಮಶ್ವ ಪ್ರೇತ ಕಾಲ ಸಮದ ಸಿದ್ಧ ಪುಷ್ಟಿದ ಧರ್ಮೋರ್ತಾಂ ಜಂ ಚಿಂ ಸ್ವಸ್ತಿ ಸ್ವಸ್ತಿ ಮೇ ಸ್ವಾಹ ಲಕ್ಷ್ಮೀ ಪ್ರೇಂತ ವರ್ಷ ಪ್ರೇಂತಾಂ ಪ್ರೇಂತಾಂ ತಿಥೀಕರಣ ನಕ್ಷತ್ರ ವಾರ್ಧ ಮೂರ್ ಗ್ರಾಮಾದಿ ಸರ್ವೇ ಗುರು ದಕ್ಷಿಣ ಕಾಠೋಣ ನಿರ್ಮಾಣ ನಾಮ ದೇಶ ಧನ ದಾನ ದುತಿ ಬಲ ಕೀರ್ತಿ ಸಾಮದ ಪ್ರಾಮೋದ ಭವತು ತದಾಸ್ತು ಶಾಂತಿರ್ಭವತು ತದಾಸ್ತು ಕಾಂತಿರ್ಭವತು ತದಾಸ್ತು तुष्टिर्भवतु तदास्तु सिद्धिर्भवतु तदास्तु वृद्धिर्भवतु तदास्तु अविघ्नमस्तु तदास्तु आरोग्यमस्तु तदास्तु अरिष्ट तदास्तु धन कामं पुण्य साम्यन्तो घोराणि साम्यन्तो पापानि पुण्यवर्तां धर्मवर्तां श्रीवर्तां क्लोररं चां स्वस्ति भद्रं भद्रं चास्तु स्वस्ति भद्रं चास्तु झीं झीं हंस स्वस्ति स्वस्ति ते मे स्वाहा। ओम नमो रते भगवते पाषाण रत्नत्रकर्ताय दिव्य तेजमूर्ति नमः परमानंद सर्वज्ञ स्वयं वै सिद्धाय बुद्धानंद शरणंतु विलन सुखाय आशयांद सुखाय सिद्धावतर सत्यानंद प्रामृत कुंदनि नाम देश मृत्युं स्नातुकं स्न बलिकं च क्रोधं च वैरं च वायुनाग्नि सहस्रशत्रुवं च सर्वं च मिन्द सर्वं च मिन्द तर राजचोर वयं च मिन्द सर्वभयं च वृक्षिकभयं च ग्रहभयं च सर्वचामावसर परमन्त सर्वलोकं च नरक जय राज्यमारं च मिन्द सर्वसस्यधनमारक्षमारं च मिन्द सर्वसस्यमारं च धान्यमारं च गलपत्रवर्षमारं च मिन्द लतापत्र पुष्पमारं च सर्वफलराष्ट्रदेशं च सर्वे स्वदेशं च मिन्द सर्वेशं च मिन्द लोका वेताल डाकने शाकने वयं च सर्व वेदिनीं च मोहनीय स कर्मण दुर्गतं च मिन्द ओम सुदर्शन महाराज चक्र विक्रते जल सर्व शांतिं कुरु कुरु जनानं कुरु कुरु भगवानं कुरु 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 सर्व ग्राम नगर कुरु कुरु सर्वलोक सत्तं कुरु कुरु सर्वानंद कुरु कुरु सर्वलोक कुरु कुरु सर्वानंद कुरु सर्व दुःखमानंद पच पच कुट कुट शीघ्रं शीघ्रं सर्वशमान हुं पट् स्वाहां। ओम नमो रते भगवते श्रीमते प्रसन्न शांतिलंक शांतिकर स पापनां सर्व ओम राम ह्रीं रूं रस्यनाम सर्व शांतिं कुरु कुरु तुष्टिं कुरु कुरु रिद्धिं कुरु कुरु सिद्धिं कुरु कुरु समृद्धिं कुरु कुरु आरोग्य संपदां कुरु कुरु ह्रीं वषट् नमः स्वाहा। ओम ह्रीं नमो हरिहन्तानं सिद्धानं सूर्यनं वज्रायनं साहुनं मम रिद्धिवृद्धि समाहितं कुरु कुरु स्वाहा। ओम ह्रीं नमो हरिहन्तानं सिद्धानं सूर्यनं वज्रायनं साहुनं मम रिद्धिवृद्धि समाहितं कुरु कुरु स्वाहा। ओम ह्रीं नमो हरिहन्तानं सिद्धानं सूर्यनं वज्रायनं साहुनं मम रिद्धिवृद्धि समाहितं कुरु कुरु स्वाहा। ओम ह्रीं नमो हरिहन्तानं सिद्धानं सूर्यनं साहुनं मम रिद्धिवृद्धि समाहितं कुरु कुरु स्वाहा। चलिए अब एक सबके नाम का शांति धारा होगी। ओम नमो हरते भगवते श्री पार्श्व तीर्थंकराय श्री मत प्रभा मंडल मंडिताय ध्वज शुक्ल ध्यान पवित्राय सर्वज्ञाय स्वयंभूय सिद्धाय बुद्धाय। परमात्मने परम सुखाय त्रैलोकमय अनंत संसार बंधनाय अनंत ज्ञानांत दशांत वीर्यांत सुखाय सिद्धाय बुद्धाय त्रैलोक शंकराय सत्यज्ञानाय सत्यब्रधरणाय भंडमंडमूर्ताय उपसर्गुणाशनाय घातिकर्म शंकाय जराय अमराय अस्माकं परम पूज्यराज संताचे श्री गुणधर नंदी महाराज नामदेस्य तस्य संघस्य धर्मसेन भट्टारक पट्टाचार्य महास्वामी नामदेस्य वार्षिक शांति धारा के नाम सुनील पन्ना मयंक वनिता कोठड्या परिसर ईश्वर राजकुमार वाकड़माने परिवार संजय चेतना संजय मिंडा परिसर रूपाली तुणकर पोपटलाल गांधी अंकित रोहित समृद्धि स्वयं शीला विशा खुशी परिसर नीलिमा स्नेहा सुनय सर्वज्ञ प्राप्ति दोषी परिवार से उल्का संजय दीपचंद फड़े परिसर अमित अजय रेखा पटवर अनिता हुकुमचंद पाटनी परिसर रविराज अर्पिता पीयूष हर्षिता उमंग सक्षम परिवार से इंद्रजीत निवेदिता निशांत पूजा विषम पड़े परिवार से डॉक्टर तुषार राखी कोमल कुमार लोहाड़े परिवार से RK fertiliser Yashasvika Seema Santosh Patil में सर गुंजन नित्यानंद अर्चित जैन परिवार से निर्मल अर्चना आदिश लोहाड़े परिवार से कैलाश चंद जैन सुनीता जैन परिवार से ध्रुव सिद्धि स्वप्निल गांधी परिवार से मंजू धर्मचंद नीलम विनोद प्रांशु युवराज बाकलीवाल परिवार से नीता सात्विक ऋतु छोटे परिवार से प्रणोती चैतन्य प्रमीला चिराग प्राजक्ता भूषण सोनचा परिवार से श्रद्धा प्रदीप अनुराग अजिंक्य जैन परिवार से सुंदर सुबोध रोहित वैशाली श्रेष्ठ नमन मेहता परिवार से प्रियंका नीलेश गांधी परिवार से स्वस्तिका प्रसन्न विनोद साजी परिवार से श्रीकांत बाबुली प्रकाश शाह परिवार से राजीत आधीन परिवार से ममता महावीर जी सिद्धार्थ महिमा बड़जात परिवार से सुमन भाई श्रीपाल जी बड़जात परिवार से रेखा योगेश समृद्धि अविका बड़जाते परिवार से अपूर्व व्योम सुनीता जैन परिवार से तारा शिल्पा आशीष कार्तिक बोधिनी जैन परिवार से सुमित्रा रमेश जैन नेमिना जैन परिवार से सुमित्रा जैन इनके स्वास्थ्य लाभ के लिए नवग्रह से प्रार्थना है। इंद्रजीत निवेदिता नितेश निशांत निशम फड़े आर्यंत अभिषेक हर्षद स्नेहा परिवार से मंजू धर्मचंद जैन बाकले परिवार से निवेदिता नितेश अनिता हुकुमचंद पाटनी परिवार से पूनम प्राप्ति शीतल प्रिया जैन परिवार से सुमन दुरुकर कोल्हापुर परिवार से बीना ललित पारस स्मृति जैन परिवार से अरुण दोषी परिवार से मानिक लाल जी झुमक लाल जी सोनी परिवार से मधुमती मोतीलाल सौजी परिवार से सोहम किरण संगीता परिवार से निर्मला मखदूम परिवार से राखी अलकेश जी काला परिवार से यश शशिका सीमा संतोष पाटनी परिवार से उज्ज्वला सुमेध चंद सावजी परिवार से नीता दिलीप जतिन उन्नति परिवार से हितेश शाह सुधा कृणा परिवार से संजय दीपचंद फड़े अकलूज परिवार से वैभवी वरद विशाल विनोद दोंगड़े परिवार से आर्जव सोनाली अजय लता राज जैन परिवार से अचिंत्य जैन परिवार से अक्षय तेजस्वी परिवार से अलका बाहुबली गांधी परिवार से अलका गांधी इंदापुर परिवार से अलका जैन कोटा परिवार से अमित जैन पीयूष जैन परिवार से अनुपमा अजित पाटिल परिवार से अर्चना पाटिल परिवार से अरुण नीता ईशान संजय परिवार से अरुण पंडित पुणे परिवार से अरुण सुकुमार कटकले परिवार से आशिक प्रिया सोहम हर्षिता परिवार से आशीष सदरके परिवार से बापू साहेब ऐनापुर परिवार से बीना जैन परिवार से मेघा सरोज परिवार से चंद्रकला बाकलीवाल परिवार से चंद्रकांत अभय मधुलिका परिवार से छाया हीरालाल पाटनी परिवार से दीपा मनीष बोरा परिवार से दीपिका देविका भरत परिवार से धारा कारवा परिवार से हर्षा कौशल कारवा परिवार से हेमराज सराज श्रावणी हेगड़े परिवार से जयकुमार परिवार से जयप्रकाश कुंदा पोकळे परिवार से जयचंद कटगल परिवार से जोशना अक्करबोटे परिवार से कमल मित्तल परिवार से कनक पाटनी परिवार से कविता निमित कुमार जायसवाल जैसे परिवार से कीर्ति वसाले परिवार से ललिता जैन परिवार से माधवी गांधी परिवार से मधु निराज कसले परिवार से मंदा सावजी परिवार से मनीषा जमगे परिवार से मंजू शिरीष पाटनी परिवार से मंजूषा अमृतलाल पड़े परिवार से मनोज ममता पद्मा महेश परिवार से नमिता रोहित फड़े परिवार से नमिता सचिन होरा परिवार से नंद कुमार गांधी परिवारस्य, नवल जैन परिवारस्य, नैना आग्रेकर परिवारस्य, नीलम कांतिलाल दोबाड़ा परिवारस्य, निशा मणि सेठी परिवारस्य, निशांत निकितिश आस्था परिवारस्य, नीता ऋतु सात्विक छुटे परिवारस्य, नितिन दोषी परिवारस्य, प्रदीप दोषी अखिलेश परिवारस्य, प्रणया स्वाति कमल कड़िया परिवारस्य, प्रतिभा जैन परिवारस्य, राजिता जैन परिवारस्य, राजकुमार लक्ष्मी गरिमा निधि परिवारस्य, राकेश रीना उमंग उज्ज्वला सावजी परिवारस्य, रमन नेमिना सावजी परिवारस्य, रंजना गौरव जैन रांची परिवारस्य, रश्मि देवलसी परिवारस्य, रेखाबेन शाह परिवारस्य, रेवती राजकुमार शुभम परिवारस्य, रोमा गोटड़की परिवारस्य, रुचि अंकित मुदित परिवारस्य, साधना जगदीश कोठारी परिवारस्य, संपत जैन परिवारस्य, संगीता जैन लखनऊ परिवारस्य, संगीता पेटकर परिवारस्य, संजय ऐनापुर परिवारस्य, संयोग दिलीप महाजन अंबड परिवारस्य, सारिका गांधी परिवारस्य, सारिका कासलीवाल परिवारस्य, सतीश नेमिना सतीश निर्मला यश ठोले परिवारस्य, कामिनी मनोज काला परिवारस्य, शारदा पाटनी परिवारस्य, श्री ज्योति हर्षिका परिवारस्य, शोभा जैन परिवारस्य, शोभा विजय कुमार ठोले परिवारस्य, शोभा पारस श्रेयांस कुमार परिवारस्य, सिद्धेश तीर्थेश योगेश रुनाली परिवारस्य, सुकेश दोषी हिम्मतनगर परिवारस्य, स्नेहल कुमार पाटील परिवारस्य, स्नेहिता पार्वत पत्रावली परिवारस्य, रूपाली तुरकावर गांधी नातेपुते परिवारस्य, सुदर्शन कुलकर्णी परिवारस्य, सुधा पाचोरे परिवारस्य, सुनील कासले परिवारस्य, सुनील कुमार वसाले परिवारस्य, सुनीता जैन रांची परिवारस्य, सुनीता प्रमोद वर्धमान पाटील परिवारस्य, सुषमा वाटाणे परिवारस्य, तारा जय परिवारस्य, थावन बी जैन परिवारस्य, त्रिशला देसाई परिवारस्य, उज्ज्वला अरुण शाह पिंपलनेर परिवारस्य, उल्का संजय दीपचंद पडे परिवारस्य, उषा महावीर लोहाड़े परिवारस्य, वर्षा दोषी परिवारस्य, विजय लक्ष्मी गंगवाल परिवारस्य, विमल बाबा सोडेमापुरे परिवारस्य, विनीता पद्मराज सिंह परिवारस्य, विनोद कुमार गड़िया परिवारस्य, विनोद प्रमिला छाबरा जयपुर परिवारस्य, योगिता सुमित सांगोई परिवारस्य, अनिता सूर्यकांत साजी परिवारस्य, अपर एवं सुनीता नाशिक परिवारस्य, कस्तूरी राजकुमार सौम्या विदित शाह परिवारस्य, कैलाश सितु निधि भव्य घड़िया परिवार, दर्शन राजकुमार गांधी परिवारस्य, दर्शना विनायक सुशील पुणे परिवारस्य, पद्मावती पंडित परिवारस्य, पद्मना राहुल मुनोली परिवारस्य, प्रेरणा सिंगलकर वाज परिवारस्य, भरत कुमार चंद्र डोंगे परिवारस्य, भूमिका उत्तम चार्मी सौम्य कोटा परिवारस्य, माया प्रजा परिवारस्य, महेश सीमा संजय गांधी परिवारस्य, रूपाली जम्बो प्रकृति सक्षम परिवारस्य, रूपा जितेंद्र साजी परिवारस्य, रोहिणी अजी जितेंद्र सिद्धांत उपाध्याय परिवारस्य, अजिता भारती परिवारस्य, सुमन जैन परिवारस्य, सुमित्रा सुरेश जैन उदयपुर परिवारस्य, सोनू प्रदीप अमन मोहित गड़िया परिवारस्य, पुष्पांजलि वीरेंद्र गिरसा देवगांव राजा परिवारस्य, सारिका मनोज गंगवाल जैन परिवारस्य, चंचला विजय खौड़े परिवारस्य, हेमंत माया पल्लव जैन हरदा परिवारस्य। अभी किसी के नाम रह गए होंगे तो आपने अपने नाम आप सभी लोग लीजिए। वृत्तिवयं छिंछिंदा बिंद बिंद तुकामं छिंछिंदा बिंद बिंद रतिकामं छिंछिंदा बिंद बिंद बलिकामं छिंछिंदा बिंद क्रोधं छिंछिंदा बिंद बिंद पापं छिंछिंदा बिंद बिंद वैरं छिंछिंदा बिंद बिंद वायुधानं छिंछिंदा बिंद बिंद अग्निभयं छिंछिंदा बिंद बिंद शत्रुभयं छिंछिंदा बिंद सर्वसर्गं छिंछिंदा बिंद सर्वविघ्नं छिंछिंदा बिंद सर्वयं छिंछिंदा बिंद सराजभयं छिंछिंदा बिंद चोरभयं छिंछिंदा सदुष्टभयं छिंछिंदा बिंद सदोषभयं छिंछिंदा बिंद सरोगभयं छिंछिंदा बिंद सर्व्याधिभयं।